यदा उल्लङ्घनं कृतवान् तथा सदुःखितान् दष्ट्वेति ननु अज्ञानादेव तेषां दुःखं कथं प्रतीकारार्थम् अतः तत्राह दीनानीति विचारमाने अपि ते दीना रक्षकाभवत् अतएव तत हेतु मीनां पतो रुते इति सै मीनानां पति अन्य गोत्रतादि नस्ते स्वामिनाम् अपि भक्षयुः अतः केवलं कृपया सौगरी वक्षमाणं प्राह तत्र मीनानां क्षेममाचरयन् वस्तुतः अनर्थ एव कृत मीना सर्वैव तत्र विशेषेण दग्धा तत्प्रसंगात् अन्ये अपि जीवा तेनेव यः क्रियते तेन अनर्थ एव सम्पद्यते फलितम् एवं प्रासंगिकं परिरुच्य प्रत्योक्तम् कृष्णरदायति विशेषेण निष्क्रान्तं भगवन्तं दष्टा उत्थिता सर्ववीरेति द्वयोः संबंध हृदयाद हृदय मध्याद विशेषेण निष्क्रमणम् अकस्मात् आविर्भाव पुरास्मात् वैलक्षण्यार्थं रूपं वर्णयति दिव्यानि असृङ्गन्ध वासांसि शापवाक्यमः अत प्रविशेति अत हृदये प्रविश्य जलं तथा भवेदिति एक शाप तथापि यदि मत्स्यान् तत्रापि सैव गरुड़ नहि अन्य पक्षी तद सद्य एव प्राणैर्वियोज्यते इति परः तेन अन्यो हृदयस्य अथ तत्रत्य मत्स्यस्य भक्षणं निषिद्धं तथा विशिष्ट शापो अतएव कालीयस्य रक्षा अन्यथा मत्स्य अदनेन शापभावात् न अस्यादिति भाव अतएव सदिति पुनरुक्तं ब्रह्मवाक्याज्ञारूपम् इदम् अनुवादकं वाक्यमिति आशंक्य सत्यमेतद् ब्रवीम्यहमिति प्रमाणं नहि ब्राह्मणवादो मृषा भवति तमार्थं कालीय एव परं वेद गरुडेन सविरोधं चिकुषु तस्य आगम्य स्थानं विचारितवान् अन्यस्य एव च मध्य अवसानाभावात् न अन्यो लेनीय सर्पो जानाति अतो गरुडभीत तत्र आवासीत कष्टेन निवासित ततो दूरीकृत्य एवं प्रासिकं परिवृत्य प्रस्तुतमः कृष्णरदादिति विशेषेण निष्क्रान्तं भगवन्तं दष्टा उत्थिता सर्वभिरैभिरैति तयोः सम्बन्धं हृदात् हृदय मध्यात् विशेषेण निष्क्रमणम् अकस्मात् आविर्भाव पुरास्मात् वैलक्षण्यार्थं रूपं वर्णयति दिव्यानि संगगन्ध वासांसि अस्यति अनेन सामान्यतः पूजा निरूपिता मणिर्गणैर् आख्यानमिति विशेष पूजायां जाम्बून् अधीन परिष्कृत्य अनेन लोकत्रय पदार्थ पूजित उक्त तत्र दिव्यानि स्वस्थानानि मनय पातालस्थ सुवर्ण भूमिष्ठम् अकस्मात् उपलब्धं भगवत् सम्बन्धी मात्रेणैव च लब्ध प्राणा जाता प्रजा बालका एव उत्थिता यथा बालका उत्तिष्ठति एवं लब्ध प्राणा एते महान्तोऽपि उत्थिता परस्परं रहिता प्रजा लौकिका वा यथा प्राणो आगते उत्तिष्ठति एवं एते कृष्णे समागते उत्थिता ततोपि भगवत् सान्निध्य प्रमोदेन निवृत्ता पूर्ण आत्मान्तकरण एषा आदौ पुरुषा तरुणा पुरुषोत्तममपि पीत्वा आलिङ्गितवन्तः ततो यशोदा रोहिणी स्त्रियो उत्सुक्यं जाता ततो नंद रोहिणी स्पष्टभयात् ततो गोप्यो नन्दभयात् ततो गावो हि हे कौरवेति सम्बोधनं विश्वासार्थं सर्वैव कृष्ण समवेत्य लब्ध चेष्टा जाता लब्ध मनोरथो आहि तादृश यथा आसन क्रिया ज्ञान सक्तो संबंध उक्त रामाश्च एवं विदो जात विशेषम अपि अच्युतम आलिंगम जहासेति पूर्वं भगवद अंशो भगवते स्थित तदा सर्व समानम एव कृतवान् ततो भगवत आलिंगिते तदियो अत्र समागत इति पश्चात् जहास तुल्यतां संपादिता परीक्षा सम्यक् तेति कालीय निष्कासनम् अंतो न आश्चर्य अतो अयम् अस्य अनुभावित विश्वमेव अन्यथा क्षणेन करोति तस्य किम् इदम् आश्चर्यमिति दुःख सुखयोर्मिश्रेण प्रतिषेधमः नरा नार्य इति चतुर्विधा पीयते परमाम् एव मुदम् आपुः तेव कालं ब्राह्मणे कथमेतम् उपदिष्टा इदानीं ब्राह्मणा कथं न शान्तनं कृतवन्तः इति आशंक्य नन्दमिति विप्रा स्वयं तमेव महापुरुष केवलं कर्म जडाभीष्य गुरवो जीवनार्थं सीता तत्सम्बन्धिनो अपि तथा
अतः सकल गात्र एव ते समागत्य नंदमुचु काले एन संबंधो न भगवान तब आत्मजो दृष्टा अस्मादे विभागेन मुक्त एतावतो सर्वोदय इति सूचितं भवति यशोदाया विशेषमा यशोदा आचतैर उक्त्वा महाभागेति तेभ्यो बहुविध आश्रितवती इति विशेषेण कर्णात् घातस्य भाग्य अभिनंदति नष्टा दष्टा पुनर्लब्धा प्राप्त प्रजाया तथा ते हेतु धर्म सतीति अतो भाग्योदय जाते परिस्वज्य पश्चात् अंकमारोप्य अशोकलाम मोच एतावत् अर्धरात्रि जात तस्मिन् दिवसे न किनापि भुङ्क्तः गावं पूर्वम् शुष्कतना एव अधुना तो स्तन्न सहितापि दोहर साधना भावात् न दुग्धा जाता भगवद आगमनं प्रमोदेनेव निवृत्ता तथैव सीता इत्यात्म रात्रिमिति श्रमम् आगमनं समं चित्त श्रमो मामद्येवा मरणार्थं श्रमसेनापि कर्षिता क्षुरप्रद्यां सहिता श्रमस्य कार्यं कृत्वा गतत्वात् कार्यमेव निर्विदम् क्षुरतोषो स्वरूपं च व्रजोकश इति उत्पत्ना कालिन्द्या कुल समीपे क्रियद्दूरे कुलं विहाय वनं मध्ये शयनं कृतवन्तः तदा कालीय आविष्टो दैत्यो दोषाभिमानिनी सर्वभक्षणार्थं स्थितो मृत्युश्च एकीभूय बहिर्भूत्वा गोकुलवासिनां दाहार्थम् उद्गत इत्यातदेति आसु प्रतिक्रिया करणार्थं विपिनेन स्वयमेव उद्भूतो दारु दर्शन जन्यो वा दावा नरा शब्दवाच्यो जात सर्वपदार्थ एकीकृत्य ज्वलान् सर्वत्र एव व्रजं सुप्तमावृत्य अर्धरात्र समये प्रददुः उपक्रान्तवान् पूर्वं हि ते हि परीक्षिता ते स्नेहं स्थापयन् तदेह सम्बन्धित्वं दूरीकरिष्यन् महात्मं प्रदर्शयति अन्यथा लोके केवल स्नेह स्यात् भगवदर्थं च क्लिष्टा इति हेतु गतदेहाभिमानी ज्ञापयितुम् इदम् उच्यते अन्यथा अज्ञानाधिकारिणामेव स्युः शरीर अभिमानस्य गतत्वात् अतः तेषां व्याकुलतां प्रार्थनां चाह तद उत्थायति सम्यक् भ्रान्ता जाता अतिनिन्द्रिया दिग्देशकाल अज्ञान रहित्या अपि स्वभावतो अपि व्रजोकश कालेन पूजितं भगवन्तं दृष्ट्वा कृष्णमेव तं शरणमयुः ननु कृष्ण रक्षार्थं यत्नं कृतवन्तः प्रत्युत रक्षार्थं यत्नं कृतवन्तः प्रत्युत स्वरक्षार्थमेव कृष्णं प्रार्थितवन्तः इत्या कृष्ण भयाद्विप्सया महाभागेति तव शरणं ये अस्माकं शरणं गमनेन हेतु साधनं सर्व इति राममया मयाहु हे रामेति अभीत पराक्रमो अस्यति तालवनेन ज्ञातम् एकदेवाहु एष गौतमः शीघ्रं भक्षक तावतानेव वैष्णवानेव अस्मान् ग्रसति ग्रासे संदेह भाव द्विशब्दः नाथ परमा आशा जीवनस्येति नहि किं कर्तव्यमित्याकाङ्क्षमा सुदुस्तरावेति अयं कालाग्नि प्रलयाग्निरेव अतएव दुस्तरः अतस्तान् भक्तान् सुहृद हृदय शुद्धान् सम्बन्धिनो वा भगवत् शास्त्रं लौकिकं वा विचार्य प्राहि अतस्त्वं प्रभु ननु भवभक्तानां किं देहरक्षणेन प्रयुक्तः भगवत् समीपे मरणमेव समीचीनमिति आशङ्काहो न शक्नुमः तच्चरणमिति न हि मरणे अस्माकं चिन्ता तव चरणवियोगः भविष्यति इतिहास सोढुं शक्यते ननु चरणवियोग ननु विरोधी कथम् अङ्गीक्रियते तदाह बलिष्ठ इति चरणान् तु दूरीकरिष्यति ततः कुतो भयमिति न विद्यते कुतश्चित् भयम् अस्मान् अनेन इदानीमपि न अस्माकं भयं चिन्त्यं किन्तु शङ्कां गोत्रेण प्रार्थनायां यत् कर्तव्यं तत् कृतवान् इत्यादित्तमिति समागतस्य भग्ने निर्वापनेन एतेषां वा अन्यत्र नयनेन तावदपि विलम्बं न सहन्त इति अन्तर्कालीय सम्बन्धं कृत्वा दुष्टानां दहार्थं तम् अग्निमपि पिबत् सुखमपि पिबेति नाग्निरिताप ननु किमिति एवं कृतवान् तथा स्वजनैर्वैकल्यं निरीक्षयति सर्वैः सर्वनियन्ता दुष्टश्च अग्निः
बहिर्न स्थापनीयो अन्यथा कालांतरे उपद्रवम कुर्यात्। कालकूट भक्षणे जात गर्वस्य महादेवस्य गर्व निवारणार्थम दहनम धारणम जनित गर्व निवारणार्थम च दहनम तमपि तम पिबत्। शीघ्रमिति तेषां प्रतीति जनित भयाभावाय तस्या तस् भयाभाव अनंत इति प्रकार विशेषण प्रश्ने उत्तरमः अनंत शक्ति जागेति। अंततः एव शक्तिर्विवर्ति। यदि वायु रूपो भवेत् तथापि पिबेत्, यदि जल रूपो भवेत् तथापि सामेत्, यदि मुखं वा मुद्रयेत् तथापि पिबेत्। सर्वमुखत्वात् तथैव वा मुखं प्रसारेत् तथापि पिबेत् इति न अत्र किमाश्चर्यम् इति अर्थः। इति वर्धिनां दशम स्कंद विवरणेन च 14 अध्याय विवरणम्। उक्त 15 अध्याये पलम्बस्य वदो महान् आविशि चरित्रं वाच्यं बलवतः कुतं तत् व्रजे गतस्य कीड़ा च सर्वथा वनगोष्ठयो अंतःकरण दोष च महान् अत्र निवर्तते। पूर्वाध्यायान्ते ते दावाग्ने मोचिता इति उक्तम्। ततः स्वस्थानां कृत्यमा अथेति भिन्न प्रक्रमेण प्रातः काले जाते सर्वे स भगवान कीडार्थम एव आविर्भूत सर्व एव बन्धुभिः अवेष्टिता संतुष्ट तैरेव उपगीयमानं च गोकुले मंडितं व्रजम् आविशत्। तस्मिन् दिवसे गावो अपि गोकुल एव समानीता ननु काचित् चारणार्थं गत एतेन पूर्णंगा स्वस्थानां स्थितः कारयित्वा पश्चात् स्वयं प्रविष्ट इति ज्ञायते। एवं एकेन प्रत्याभक्तिरोक्त्वा अन्यथा दोषाभावी दोषाणां नियन्त्रणं धर्मत्वात् धर्ममपि गच्छेतम्। अयं सर्वोऽपि दोष कालकृत इति ज्ञापितुं ग्रीष्मोपद्रवं वर्णयति। भूमे गुणेन च स्वस्मिन् स्वसान्निध्यं कृतेन दोष परिहार इति कालकृतो अंतःकरण दोष स्वस्मिन् निधि सहित पदार्थ तस्मिन् एव निवृत्ते भविष्यति सूचयति। व्रजे विलिखितो एवमिति च व्रजे गोपालादनां निवेशन स्थानेन प्रसिद्धे अपि कीलतो सतो ग्रीष्मो नाम आम ऋतुर अभवदिति संबंधः। ननु भगवती विद्यमाने कथम अनभिप्रेतो ग्रीष्म तथा आगत इति तथा गोपालेनेति च गोपालेति छल कपट भूतम रूपम आयो अन्यतर अज्ञाने अपि न गच्छति द्विवचनम छद्य स्वरूपम न यो वार्तदिति छद्य रूपिणो भगवतो गुप्तत्वात् ग्रीष्म भवति। ग्रीष्म च दुष्टतमः नाति प्रियान् शरीरमिति शरीरमात्म परिग्रह अवताम नाति प्रियान् केषाञ्चित् भीतानां प्रिय इति अतिपदं तर्हि तन्निवृत्त्यर्थं भगवान् आविर्भावं कुर्यात् इति आशंक्य तस्य दोषस्य अन्यतेव निवृत्तिमः स च इति चकारात् अन्येऽपि दोषा वा तादृश वृन्दावनस्य ये गुणा